ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం సహనావవతు సహనో భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. నమః సర్వేభ్యః. భవతాం సಮೇషాం కృతే కార్యక్రమే అస్మిన్ స్వాగతీకరణం కరోమి. టీం త్రయీ इति प्रकल्पद्वारा वाङ्मय भारती इति एकः मासिकः कार्यक्रमः समायोजितः. अत्र प्रतिमासम् अस्माकं ज्येष्ठाः सुहृदः आगत्य एकं विषयम् अधिकृत्य उपन्यासं कुर्वन्ति. मासिकी उपन्यासमालिका इयं वाङ्मय भारती इति. पूर्वम् उपन्यासद्वयं सञ्जातम्. एतत् तृतीय उपन्यासकार्यक्रमः. अयं तृतीय उपन्यासकार्यक्रमः वर्तते. सत्रगोचरः चम्पूरामायणं, तत्रापि चम्पूस्वारस्यम् इति. इमं विषयम् अधिकृत्य विषयोपस्थापनं करोति विद्वान् भोजराजः. तथैव सत्रे अस्मिन् अध्यक्षत्वेन समागताः आचार्याः विजयकुमारवर्याः. इतयोः वचसा स्वागतीकरणं कृत्वा सम्प्रति मङ्गलाचरणं करोतु इति प्रियंवदा भगिनीं प्रार्थये. शारदे करुणानिधे सकलानवाम्ब सदा जना. शारदे करुणानिधे सकलानवाम्ब सदा जना. चारणादिमगीत वैभव पूरिताखिल दीप्तदे. शारदे करुणानिधे सकलानवाम्ब सदा जना. भर्मभूषण भूषिते वररत्न मौळि विराजिते. भर्मभूषण भूषिते वररत्न मौळि विराजिते. शर्मदायिनि कर्ममोचनि निर्मलम् कुरु मानसं. शारदे करुणानिधे सकलानवाम्ब सदा जना. चारणादिमगीत वैभव पूरिताखिल दीप्तदे. शारदे करुणानिधे सकलानवाम्ब सदा जना. हस्तसन्धृत पुस्तकाक्षपटी सुधाघटमुद्रिके. हस्तसन्धृत पुस्तकाक्षपटी सुधाघटमुद्रिके. कस्तवास्तिः वर्णने चतुरो नरः खचरोऽथवा. शारदे करुणानिधे सकलानवाम्ब सदा जना. चारणादिमगीत वैभव पूरिताखिल दीप्तदे. शारदे करुणानिधे सकलानवाम्ब सदा जना. धन्यवादाः.
प्रियंवदायै भगिनी अथ मित्रं गणेशं प्रार्थये सत्राध्यक्षाणां भारतीबन्धोश्च परिचयं स्वागतीकरणं च करोतु इति। नमस्काराः। वाङ्मय भारती मालिकायां तृतीयं कुसुमं स्वारस्यं चम्पूरामायणम् अधिकृत्य अद्यतनसत्रं प्रचलति। सत्रस्यास्य अध्यक्षत्वेन समागताः प्रोफेसर् CG विजयकुमार मेनन् महाभागाः। आदर्श विश्वविद्यालयः कोझिकोड अस्मात् एतेषां वृत्तिजीवनं प्रारब्धम्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये आचार्यत्वेन नियुक्तिं प्राप्य तत्रैव परिसरे कुलसचिवत्वं च सम्प्राप्य परिसरस्य सर्वतोमुख अभिवृद्धये कृतश्रमाः इमे वर्तन्ते। तदुत्तरकालं महर्षि पाणिनि संस्कृत एवं वैदिक विश्वविद्यालयस्य कुलपतिस्थानं च अलङ्कृत्य स्वेषाम् उत्तमकार्यशैल्या कृतनामानः सन्ति। छात्रवत्सलाः इमे इति शिष्यैः एव पुरस्क्रियन्ते। सद्यः संस्कृतभारत्याः दक्षिणक्षेत्रस्य अध्यक्षत्वेन स्थानमलङ्कृत्य अस्मान् मार्गं निर्दिशन्तः वर्तन्ते। ईदृशान् अहम् अस्मिन् सत्रे स्वागतीकर्तुं सन्तोषम् अनुभवामि। महोदय स्वागतम्। सत्रे अस्मिन् भारतीबन्धुत्वेन विषयम् उपस्थापयति विद्वान् भोजराजः। कर्णाटकदेशस्य चित्रदुर्गमण्डलतः अयं वर्तते। प्रबोधिनी गुरुकुले वेदविज्ञानगुरुकुले च स्वस्य अध्ययनं समाप्य वेदविज्ञानगुरुकुले इदानीमपि पाठयति आन्लैन् माध्यमेन। तथा च अनेन अद्वैतवेदान्ते विशेषश्रमः कृतः। सद्यः राष्ट्रीयसंस्कृतविश्वविद्यालये UGC नेट्तः यत् JRF इति प्राप्यते तां धनराशिम् अपि अयं लब्धवान् अस्ति। ततः विद्यावारिधिं लभमानः वर्तते। सद्यः कोयमत्तूर् प्रदेशे अमृता विश्वविद्यालये कार्यरतः। अस्मिन् सत्रे चम्पूस्वारस्यम् इति विषयम् अधिकृत्य अस्मान् उद्दिशति। अस्मिन् कार्यक्रमे वेदविज्ञानगुरुकुलस्य प्राचार्याः महाबलेश्वरभट्टाः अपि समायाताः। आचार्याः भवतां कृते अपि स्वागतम्। अन्ये बहवः सन्ति। भारतीबन्धोः विषयं वयं शृणुमः। प्रश्नाः सन्ति चेत् अन्ते वयं प्रश्नोत्तरकार्यक्रमेऽपि प्रष्टुं शक्नुमः इत्युक्त्वा विरमामि। श्रीगुरुभ्यो नमः। विद्वन्नदीव्रातसहस्रपूर्णं तथा सहस्रप्रभुरत्नपूर्णं वेदादिवाक्यार्थतरङ्गलोलं सभासमुद्रं प्रणमामि मूर्ध्ना। समागतान् सर्वान् प्रणिपत्य साक्षात् अद्यतन निरूपणं प्रति प्रवेशं करोमि। चम्पूस्वारस्यं भारती वाङ्मय भारती कार्यक्रमे तृतीयमिदं सत्रं वर्तते। अस्मिन् सत्रे रामायणस्य काण्डत्रयं विषयत्वेन स्वीकृत्य निरूपणीयमिति वस्तुतः आदौ अस्माभिः चिन्तितं, परन्तु चम्पूः तथा सुन्दरी वर्तते। तत्र प्रत्येकं श्लोकं निरूपयितुं पर्याप्तः कालः अयं न सम्भवति। अतः कञ्चन एव विषयभागं बालकाण्डे प्रथमार्धम् एवं स्वीकृत्य विषयनिरूपणं प्रथमतया अत्र ये उपस्थिताः सर्वे प्रायः चम्पूरामायणस्य अध्ययनं कृतवन्तः स्युः। अतः चम्पोः स्वरूपमपि ते अवश्यं जानन्ति। काव्यं यदि वयं पश्यामः संस्कृतसाहित्यविभागे दृश्यकाव्यं श्रव्यकाव्यम् इति विधा विभागः सामान्यतया दृश्यते। तत्रापि श्रव्यकाव्ये पद्यं गद्यं चम्पूः इति त्रिधा भेदः। इतोपि विभागाः सन्ति। प्रधानतया एते विभागाः अस्माभिः द्रष्टुं शक्यन्ते।
पद्यं नाम यत्र वृत्तबन्धो भवति तत्र मालिनी वसन्ततिलका शार्दूलविक्रीडितं नैकानि छन्दांसि प्रसिद्धानि तादृशैः वृत्तैः यदि इयं संस्कृतभाषा बद्धा तर्हि सः प्रकारः पद्यप्रकारः इति उच्यते। यत्र वृत्तबन्धो नास्ति तादृशः काव्यप्रकारः गद्यम् इत्युच्यते। यत्र तु उभयोः अपि समाहारं भवति तादृशः काव्यप्रकारः चम्पूः इत्युच्यते। गद्यपद्यमयं काव्यं चम्पूः इत्यभिधीयते इति प्रसिद्धा सूक्तिः प्रायेण सर्वैः श्रुता भवति। अत्रैव राजा भोजः प्रथमेषु श्लोकेष्वेव स्वयं वर्णयति। गद्यानुबन्धरसमिश्रितपद्यसूक्तिः हृद्या हि वाद्यकलया कलितेव गीतिः इति। तेनैव चम्पोः स्वरूपं वयम् अवगन्तुं शक्नुमः। यस्मिन् काव्यप्रकारे गद्यं पद्यं च मिश्रितं भवति स च भागः चम्पूः इति। अस्य निरूपणात् प्राक् ग्रन्थकर्तुः कश्चन परिचयः क्रियते, अल्पः परिचयः। अयं भोजः मालवदेशस्य साम्राट् आसीत्। इतिहासानुगुणं यदि अवलोकयामः 11 शतके अस्य शासनम् आसीदिति अवगन्तुं शक्यते। स्वयमयं कविः इतरेषां कवीनां पोषकश्च। कथासु वयम् इदम् अवश्यं श्रुतवन्तः स्मः। बाणः, दण्डी, भवभूतिः इत्यादयः अस्य आस्थाने आसन् इति। प्रसिद्धतया कालिदासः अपि अनेन सह आसीत् इति कथा श्रूयते। कदाचित् इतिहासदृष्ट्या सः विक्रमादित्यस्य आस्थाने आसीत् इत्यपि प्रथा वर्तते। स्वयमयं कविः इति अत्यन्तम् आनन्देन वक्तुं शक्नुमः। तथा अस्य काव्यरीतिः दृश्यते। न केवलं काव्यशास्त्रे अस्य परिणतिः, यदि वयम् अनेन रचितान् ग्रन्थान् अवलोकयामः बहुषु शास्त्रेषु अस्य गतिः दृश्यते। यदि सङ्कलनं कुर्मः 480 संख्याकान् ग्रन्थान् अयं राजा रचितवान्। राज्यशासनेन सह अस्य ग्रन्थनिर्माणसामर्थ्यम् एवम् अद्भुतमासीत्। केवलं संक्षेपतया कांश्चन ग्रन्थान् स्मारयामि। शृङ्गारप्रकाशः, एवं व्याकरणशास्त्रे सरस्वतीकण्ठाभरणं, योगशास्त्रे राजमार्ताण्डः इति वृत्तिः, रसायनशास्त्रेपि गतिरासीत् मृगाङ्गकवचं राजमृगाङ्गकरणम् इति ग्रन्थः। एवं कोशग्रन्थोऽपि कश्चन अस्ति यत्र नाममालिका इति अनेन रचितः। अनन्तरम् अश्वशास्त्रमेकं वर्तते। अश्वशास्त्रेपि अस्य ग्रन्थः शालिहोत्रमिति। अनन्तरं गद्यकाव्यं प्रथमेकमनेन रचितमस्ति चम्पूरामायण अतिरेकेण शृङ्गारमञ्जरीकथा इति। अनन्तरं तत्त्वशास्त्रेषुपि अस्य गतिः दृष्टा। शैवसिद्धान्तमाधारीकृत्य तत्त्वप्रकाशः इति एकः ग्रन्थः अनेन रचितः। एवं धर्मशास्त्रे व्यवहारमञ्जरी इति एकः ग्रन्थः। शिल्पशास्त्रेपि अस्य गतिः तद् द्रष्टुं शक्नुमः, यत्र प्रसिद्धमेकं पुस्तकं समराङ्गणसूत्रधारः इति। अपि च अन्यदेकं शास्त्रं नौकाशास्त्रं, तत्रापि युक्तिकल्पतरुः इति एकः ग्रन्थः। एतेषु सर्वेष्वपि प्रसिद्धम् एकं पुस्तकम्, एकः ग्रन्थः चम्पूरामायणं। चम्पूसरणिम् अवलोकयामः चेत् वेदकालात् वयं क्रमं लब्धुं शक्नुमः। वेदाः स्वयं चम्पूशैल्या निर्धारयितुं शक्यन्ते। ततः परं महाभारतम्। एवं क्रमेण अवलोकयामः चेत् यदि गणनां कुर्मः प्रसिद्धतया प्रथमतया चम्पूरामायणम् आगच्छति। तादृशं चम्पूरामायणं वाल्मीकिना रचितं रामायणम् आधारीकृत्य रचितं काव्यप्रपञ्चं प्रति दत्तवन्तं भोजं प्रति धन्यवादान् समर्पयामि इति संक्षेपतया कविपरिचयः। वयम् अस्य काव्यस्य मङ्गलं पठित्वा ततः परं काव्यरसास्वादनं कर्तुं गच्छामः। प्रथमः श्लोकः मङ्गलश्लोकः, यत्र आशीर्वादात्मकं मङ्गलम् इत्येव प्रसिद्धिरस्ति। मङ्गलेषु त्रिधा विभागः सर्वैः परिचितः। तत्र नमस्कारात्मकं मङ्गलम्, आशीर्वादात्मकं मङ्गलं, वस्तुनिर्देशात्मकं मङ्गलमिति। आशीर्वादात्मके मङ्गले अयं श्लोकः अत्यन्तं प्रसिद्धः। अत्र अलङ्कारोऽपि आशीरलङ्कारः इत्येव। लक्ष्मीं तनोतु नितराम् इतरानपेक्षम् अङ्घ्रिद्वयं निगमशाखिशिखा प्रवालं
हैरम्बमम्बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधारधुरन्धरन्नः। विनायकस्य श्रीगणेशस्य प्रार्थनापुरस्सरम् अस्य ग्रन्थस्य आरम्भः अस्माभिः द्रष्टुं शक्यते। गणेशस्य पादयुगलं नः सर्वेषां कृते मङ्गलमातनोतु, लक्ष्मीं सम्पदं विस्तारयतु इति अनेन प्रार्थयति। अत्र आशीः नाम अभिलषितार्थवस्तुसिद्धिः, वस्तुशासनम् इति वक्तुं शक्नुमः। तादृशी लक्ष्मीः अस्माकं सर्वेषां भवतु इति। तत्र गणेशस्य अत्यन्तं सुन्दरं वर्णनमस्ति। गणेशपादयुगलस्य वर्णनं, यस्य पादयुगलम् अम्बुरुहडम्बरस्य चौर्यं करोति। अम्बुनि रोहति यत् पङ्कजं कमलं, तद् अत्यन्तं सुन्दरम् इति यदा उपमानादिकं स्वीकुर्मः तत्र उपयुज्यते। तस्यापि सौन्दर्यम् अतिशेते गणेशस्य पादयुगलम्। अतः अम्बुरुहस्य यद् आडम्बरं सौन्दर्यमस्ति तत् चौर्यं कर्तुं सामर्थ्यं यस्य पादयुगलस्य, तादृशं सुन्दरं गणेशस्य पादयुगलम् अस्माकं लक्ष्मीं तनोतु। कथं? विघ्नाद्रिभेदशतधारधुरन्धरञ्च। स्वयं गणेशः विघ्नराजः, सः विघ्नानाम् आभरणेऽपि समर्थः, निवारणेऽपि समर्थः। तादृशः विघ्नराजः, विघ्नानाम् अद्रिः, विघ्नाद्रिः, तस्य नाशनं कर्तुं यः शतधारः वर्तते, वज्रायुधः, तत्सदृशः अस्य पादयुगलम्। यदि इन्द्रस्य कथां स्मरामः, इन्द्रः पर्वतानां संहारं कर्तुं, नाशनं कर्तुं, नाशनम् इति नाभिप्राय, तस्य पक्षयोः निवारणं कर्तुं वज्रायुधस्य उपयोगं करोति। तद्वत् अस्य पादयुगलं विघ्नानामेव नाशकम् इति स्वीकृत्य तादृशं गणेशस्य अङ्घ्रिद्वयम् अत्र अस्माकं लक्ष्मीं विस्तारयतु इति प्रार्थना। अपरमेकं विशेषणं दृश्यते, निगमशाखिशिखाप्रवालं। निगमाः वेदाः, निगमाः एव शाखिनः, शाखिनः नाम वृक्षाः इति। वृक्षाणां शिखा, अत्र वेदवृक्षाणां शिखा नाम उपनिषदः। शिखा प्रवालं यत् नव पल्लवं भवति तत् सदृशं भवति इत्युक्तौ यत्र समग्रस्य वेदान्तस्य तत्त्वं गणेशस्य चरणयुगले द्रष्टुं शक्नुमः, तादृशम् अङ्घ्रिद्वयम् अस्माकं लक्ष्मीं विस्तारयतु इति। इतोप्येकं विशेषणमस्ति, इतरानपेक्षं यस्य भजनं कुर्मः चेत्, यस्य प्रार्थनां कुर्मः चेत् अन्यस्य प्रार्थनायाः अपेक्षा एव नास्ति, तादृशं चरणयुगलम् अस्माकं सम्पदं विस्तारयतु इति प्रार्थनापुरस्सरम् अस्य ग्रन्थस्य आरम्भः दृश्यते। अत्र शब्दालङ्कारः, अर्थालङ्कारः इति द्वावपि अत्यन्तं प्रसिद्धौ। विशेषेण अत्र वसन्ततिलकावृत्तं द्रष्टुं शक्नुमः। यदि चम्पूरामायणम् अवलोकयामः, भोजस्य अयम् अलङ्कारः अत्यन्तं प्रियः। उक्ता वसन्ततिलका तभजा जगौगः इति सा शैली अत्र दृश्यते। अनन्तरम् अत्र वृत्यनुप्रासः अस्ति। एकदविप्रभृतीनां तु व्यञ्जनानां यदा भवेत् आवृत्तरि यत्र सन्दर्भे वृत्यनुप्रास इष्यते इति। बहूनाम् अक्षराणाम् अत्र पुनरावृत्तिः दृश्यते। तथा शब्दालङ्कारैः अर्थालङ्कारैश्च समग्रमपि काव्यं भूयिष्ठमस्ति इति प्रथमे मङ्गलश्लोके एव ख्यापयति अयं कविः। तदनन्तरं गणेशस्य पादयुगलवन्दनानन्तरं ब्राह्मणानां वन्दनं करोति। ब्राह्मणवर्णवन्दनानन्तरं स्वस्य चम्पू स्वरूपं वर्णयति। सः श्लोकः तदानीं पठितः, यत्र सः गद्यानुबन्धरसमिश्रितपद्यसूक्तिः हृद्या हि वाद्यकलया कलितेव गीतिः तादृशीं चम्पूं मम रसना ददातु इति प्रार्थयति। तत्र तत्र चितान् श्लोकान् एव निरूपयितुम् इच्छामि। कथानुसारेण गच्छामः। रामायणस्य या कथा सा एव कथा। अत्र मूलकवेः अर्थात् वाल्मीकेः स्मरणं करोति भोजराजः। स्मरणं कृत्वा तस्य नमस्कारमपि करोति। तस्य वाल्मीकेः नमस्कारं यदा करोति तत्र वदति, स्वयं भगवान् वाल्मीकिः अत्यन्तं कष्टेन इदम् आनीतवान्, तेन महता कष्टेन आनीतम् उपयुज्य मया
अल्पप्रयासेन एकं काव्यं क्रियते इति। तेन रूपेण मूलकर्तुः स्मरणं कृत्वा तत्र गौरवसमर्पणमपि करोति। सः श्लोकः एवं श्रूयते। वाल्मीकिगीतरघुपुङ्गवकीर्तिलेशैः तृप्तिं करोमि कथमप्यधुना बुधाना गङ्गाजलैर्भुविभगीरथयत्नलब्धैः किन्तर्पणन्न विदधाति नरः पितॄणाम्। यथा भगीरथः महता प्रयासेन गङ्गां भुवम् आनीतवान्, परन्तु तज्जलमुपयुज्य अद्यापि जनाः पितृतर्पणादिकं यच्छन्ति इति। तद्वत् वाल्मीकिना यत् कीर्तितं रामायणं तस्य लेशमेव तत्र रघुनायकः भवति रामः। तस्य या कीर्तिः तत् अत्यन्तं लेशः यः तमेव स्वीकृत्य समग्रं काव्यं रचयामि इति निरूपयति ग्रन्थकारः। तत्र वर्णनाचातुर्यं वयं द्रष्टुं शक्नुमः। वर्णनाचातुर्यात् प्राक् कथाभागं स्मारयामि। आदौ तु भगवान् नारदः, महर्षिः नारदः वाल्मीकि आश्रमम् आगच्छति। तत्र नारदमुद्दिश्य वाल्मीकिः पृच्छति, कोऽन्वस्मिन् साम्प्रतं लोके भगवान् कश्च वीर्यवान् इति। षोडशगुणसहितः सः प्रश्नः। तादृशाः गुणाः जगति एकस्मिन्नेव परमपुरुषे सन्ति, सः रामः इति समग्रं रामायणम् अल्पया शैल्या निरूपयति नारदः। तदनन्तरम् अयं वाल्मीकिः स्वस्य शिष्येण सह तमसा नदीं गच्छति। वाचन्निशम्य भगवान् चतुनारदस्य प्राचेतसः प्रवचसां प्रथमः कवीनां माध्यन्दिनाय नियमाय महर्षिसेव्यां पुण्यामवाप तमसां निहन्त्रीम् इति। अत्र तमसां निहन्त्रीम् इत्यत्र शब्दचातुर्यं द्रष्टुं शक्नुमः। तमसा नदी या वर्तते सा तमसः अज्ञानरूपिणः अन्धकारस्य तमोगुणस्य वा निहन्त्री, तादृशीं नदीं प्राप्तवान् इति। अत्र मूलं रामायणं किञ्चित् दर्शयामि। यदा वाल्मीकिः स्वशिष्येण सह तत्र गच्छति, अत्र उल्लिखितः श्लोकः तेन उच्यते। अकर्दममिदं तीर्थं भरद्वाजनिशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा इति। यद्यपि इदं चम्पूस्वारस्यं तथापि वाल्मीकेः कथं दृष्टिः आसीत् इति अत्र एकः अत्यन्तं सुन्दरः उत्कृष्टं उपमानत्वेन वयं दर्शयामः। अत्र जलस्य शुद्धता तादृशी वर्तते, यथा सन्तः सज्जनाः भवन्ति, तेषां मनः यथा शुद्धं भवति तद्वदिदं जलमस्ति इति वाल्मीकिः कथयति। तदेव अनुमुद्य अयं भोजः एतादृशं सुन्दरं श्लोकं रचितवान्। ततः परं रामायणस्य रचना प्रसङ्गम् अवतारयति। तत्र कञ्चन क्रौञ्चमिथुनादेकं पञ्चशरविद्धमपि व्याधेनानुविद्धं निध्यायतः बद्धानुकम्पस्य भगवतः वाल्मीकेः वदनारविन्दात् छन्दोमयी काचिदेवं निस्ससार सरस्वती। कथां वयं जानीमः, अतः कथाभागं शीघ्रं योजयामि। यदा वाल्मीकिः तमसा नदीं प्राप्नोति तत्र वृक्षस्य उपरि क्रौञ्चपक्षिद्वयं भवति। तत्र एकः पुरुषपक्षिः, अपरः स्त्रीपक्षी, दम्पती, तयोः एकं व्याधः स्वबाणेन हन्ति। एतावता एव सः पञ्चशरविद्धः। पञ्चशरो नाम मन्मथः। मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः। तत्र तस्य पञ्चबाणाः श्राव्यन्ते। पञ्चशरः नाम मन्मथः इत्युक्तौ सः स्वस्य संसारे मग्नः पक्षिः। तम् अयं व्याधः स्वस्य तीक्ष्णेन बाणेन हन्ति इति यथा करुणारसस्य प्रादुर्भावः स्यात् तादृशः प्रसङ्गः। वयं रामायणस्य प्रधानरसः करुणारसः इति द्रष्टुं शक्नुमः। तत्र मूलं केन्द्रं भवति इदं स्थानम्। अतः भगवान् वाल्मीकिः अनुकम्पेन बद्धः सन् तं व्याधं शपति। तस्य यः शोकः आसीदन्तः सः श्लोकत्वेन परिणतो भवति। सः अयं प्रसिद्धः श्लोकः, प्रथमः श्लोकः। मानिषादिप्रतिष्ठान्तम् अगमशाश्वती समाः यत्क्रौञ्चमिथुनादेकमवधीः काममोहितम् इति। हे व्याध, हे निषाद, त्वं प्रतिष्ठां मा अगमः, त्वस्य यशः कदापि मा भवतु। शाश्वतीः समा नाम
कचित्सु अपि संवत्सरेषु एषा कीर्तिरेव तव न स्यात्। किमर्थं काममोहितं क्रौञ्चमिथुनादेकं त्वं यतः अवधिः अतः तव प्रतिष्ठा मा भूत् इति तस्य यः शोकः सः श्लोकत्वमागतः इति वाल्मीकि रामायणेपि वयं द्रष्टुं शक्नुमः। तत्र करुणारसस्य निरूपणमस्ति। अपि च अन्यदेकं स्मारयितुम् इच्छामि। अयं श्लोकः बहुभिः व्याख्यातृभिः अन्यया शैल्या अपि योजितः दृश्यते। कदाचित् तत्र मानिषाद इत्यत्र एकं पदं समस्तं कुर्वन्ति। मा नाम लक्ष्मी, इन्दिरालोकमाता मा रमामङ्गलदेवता। लक्ष्मीनिवासः इत्युक्तौ श्रीमन्नारायणः स्वयं रामः। सः रामः काममोहितं रावणं हन्तीति कृत्वा शाश्वतीः समाः प्रतिष्ठामेव त्वम् अगमः, सर्वदा तव यशः अस्मिन् जगतीतले तिष्ठतु इति प्रार्थना। अन्यदेकं व्याख्यानं द्रष्टुं शक्नुमः। निषादः इत्युक्तौ रावणः, रावणं प्रति शापरूपः अयं श्लोकः प्रारम्भे रामायणस्य प्रारम्भभागे स्थापितः इत्यपि व्याख्यानम्। इति एकमेव श्लोकं बहवः व्याख्याकाराः बहुविधया शैल्या निरूपयन्ति इति अत्र विशेषः। एतदनन्तरं तमसा नद्यां समयोचितं कृत्यं निर्वर्त्य ते प्रतिगच्छन्ति। तत्र यदा ते स्वस्य आश्रमं प्रतिगच्छन्ति तत्र स्वयं हिरण्यगर्भः ब्रह्मा आविर्भूतो भवति। वाल्मीकौ एषा वाणी इदानीम् आविर्भूता। वाणी नाम स्वयं सरस्वती भाषा, तस्य मुखारविन्दात् बहिः निःसृता। तत्रापि अत्र कवेः चातुर्यं पश्यन्तु। वाणीविलासमपरत्र कृतोपलम्भम् अम्भोजभूरसंहमान इवाविरासीत् आभाति यत्कृतिरवेकविध प्रपञ्च व्याजेन्द्रजालविधिसाधकपिच्छिकेव इति एकः श्लोकः आगच्छति मध्ये। तत्र सः कथयति, ब्रह्मणः पत्नी सरस्वती वाणी, सा इदानीं ब्रह्मलोकं परित्यज्य वाल्मीकेः मुखारविन्दं प्रति आगता। अतः स्वस्य पत्नी स्वगृहे नास्ति इति इदं सोढुम् अशक्तः ब्रह्मा तत्र आविर्बभूव इति वद अत्र उत्प्रेक्षां निर्वहति। उत्प्रेक्षालङ्कारो नाम सम्भावना स्यादुत्प्रेक्षा वस्तुहेतुफलात्मना इति। अत्र वस्तुतः ब्रह्मा तेन कारणेन नागतवान्, तथापि कविः तादृशं स्वारस्यमत्र आविर्भावयति। तथा प्रत्यक्षीभूतः ब्रह्मा वाल्मीकिनमुद्दिश्य कथयति। ततः परमहर्षेण महर्षिणा विधिवदभ्यर्चितः परमेष्ठी मध्यमलोकेऽपि स्ववृत्तं प्रकाशयितुं किल भवन्तमेव उपतिष्ठमानया अनया भारत्या रामचरितं यथाश्रुतं व्याक्रियताम् इति व्याहृत्य अन्तरधात्। परमेष्ठी नाम ब्रह्म। सः कथयति, स्वयं सरस्वती त्वां चितवती। किमर्थं? सा इदानीं ब्रह्मलोके तु विलसत्येव, मध्यमलोके, मध्यमलोको नाम अयं मनुष्यलोकः भूलोकः, अत्रापि स्वस्य स्वरूपम्। अतः वयं वाल्मीकिमहर्षिणम् आदिकविः इति कथयामः। समग्रस्य संस्कृतवाङ्मयस्य प्रथमस्थाने इदम् आद्यकाव्यं रामायणं तिष्ठति। तेन मुखेन सरस्वती आविर्बभूव इति अत्र ख्यापयति भोजः। स्वयमेव भारती त्वाम् उपतिष्ठमाना। किमर्थम् उपतिष्ठमाना नाम स्ववृत्तम् अस्मिन् मध्यमलोकेऽपि प्रकाशितं स्यादिति। अतः तस्याः साहाय्येन समग्रमपि रामचरितं यथाश्रुतं, पूर्वमेव सः नारदमुखात् श्रुतवान्, अतः तद् रामचरितं यथावत् व्याख्यानं करोतु इति ब्रह्मणः आदेशः। ब्रह्मणः आदेशं श्रुत्वा अयं तस्य रचनस्य प्रारम्भं करोति। तत्र वाल्मीकि रामायणेपि एतादृशः श्लोकः दृश्यते। मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती इति ब्रह्मा इदं कथयति। अतः इदं रामायणस्य रचनम् आरभते वाल्मीकिः। तच्च रामायणम् अत्यन्तं सुन्दरम्। अथ सरचरयोनेः आज्ञया रामवृत्तं करबदरसमानं प्रेक्षदृष्ट्या प्रतीच्य शुभमतनुतकाव्यं स्वादुरामायणाख्यं मधुमयभणितीनां मार्गदर्शी महर्षिः। अयं महर्षिः मधुमयभणितीनां मार्गदर्शी। अस्य वचनानि तथा मधुसमानाः भवन्ति। तादृशः अयं महर्षिः सुन्दरतया
रामायणाख्यं काव्यं निर्मितवान् इति तत्र श्लोकार्थः। क्षम्यतां, रामायणनिर्माणानन्तरं केभ्यः इदं दातव्यं, कयोः द्वारा प्रदर्शनीयम् इति सः इच्छति। तदानीं कुशलवयोः निरूपणं भवति। कुशलवौ तत्र आगच्छतः, यतः तत्काले सीता तस्मिन्नेव आश्रमे कुशलवौ प्रसूते। तौ कुशलवौ च वाल्मीकेः शिष्यौ। उपागतौ मिलितपरस्परोपमौ बहुश्रुतौ श्रुतिमधुरस्वरान्वितौ विचक्षणौ विविधनरेन्द्रलक्षणौ कुशीलवौ कुशलवनामधारिणौ इति तत्र निरूपणमस्ति। तस्मिन् श्लोके अयं शब्दद्वयेन तयोः शास्त्रपाण्डित्यं गानादिपाण्डित्यमपि निरूपयति कविः। कुशीलवौ इति शब्देन गायनकौशल्यम् अभिव्यञ्जयति। बहुश्रुतौ इति शब्देन शास्त्रपरिज्ञानं ज्ञापयति। एवं विध निरूपणं तत्र चम्पोः स्वारस्यं वर्धयति। तदनन्तरम् एतौ गच्छतः सर्वत्र रामायणं गायन्तः रामस्य आस्थानं गच्छतः। रामश्च एतयोः गानेन श्रुत्वा स च न जाने एतौ स्वस्यैव पुत्राविति, परन्तु रामायणं श्रुत्वा स्वस्य आस्थानम् आमन्त्रयति। रामस्य आस्थाने रामायणगानं प्रारभ्यते। आरम्भे च अस्तिप्रशस्ता जनलोचनानाम् आनन्दसन्दायिषु कोसलेषु आज्ञासमुच्चारितदानवानां राज्ञामयोध्येति पुरीरघूणाम् इति श्लोकेन अयोध्यायाः निरूपणं क्रियते। तत्र दशरथः कथं राज्यं शास्ति इति निरूपणं क्रियते। दशरथः सर्वविधसम्पदा युक्तः चेदपि एकं खिन्नमनोभावं रक्षति स्म। तस्य स्वरूपवर्णनमपि अत्यन्तं सुन्दरं दृश्यते। वृन्दारकारि विजये सुरलोक लब्ध मन्दारमाल्य मधुवासित वासभूमिः दशरथः इत्युच्यते। सः इन्द्रस्य साहाय्यार्थं यदा स्वर्गं गच्छति स्म तत्र तं प्रति मन्दारपुष्पमाल्यानि स्थापयन्ति स्म। मन्दारादिवृक्षाः स्वर्गे एव उपलभ्यन्ते। तादृशपुष्पमालाभिः युक्तः अयं यदा प्रत्यागच्छति स्म ताः वासनाः अस्य आस्थाने प्रसृताः भवन्ति स्म। तादृशी अयोध्या, तादृश्याम् अयोध्यायां सर्वविधसम्पद्भिः युक्तः दशरथः राज्यं शास्ति। परन्तु पुत्राः न आसन् इति क्लेशः। तं क्लेशं परिमार्जयितुं मन्त्रिभिः सह उपविशति। तत्र सुमन्त्रः तं वदति यत् ऋष्यशृङ्गमहर्षिः यदि पुत्रकामेष्ठियागं कारयति तस्य महिम्ना त्वं पुत्रं प्राप्तुं शक्नोषि इति वदति। तथा च अस्य मनसि यः क्लेशः सः शान्तः भवति। तत्र एकं पदं निरूपयति भोजः, शान्ताधिः शान्ताकुटुम्बिनं सम्बन्धिनम् इति। शान्ता इति ऋष्यशृङ्गमहर्षेः पत्न्याः नाम। कासुचित् कथासु दशरथस्य पुत्री इत्यपि वर्णनं द्रष्टुं शक्यते। स च शान्ताकुटुम्बी, तत्प्राक् अन्यः शब्दः नियोजितः शान्ताधिः इति। अत्र चम्पाम् अयमेव विशेषः। पद्यभागे वृत्तबन्धः, माधुर्यं, प्रसादः एते गुणाः द्रष्टुं शक्यन्ते। गद्यभागे ओजः, प्रासः, अनन्तरं समासभूयस्त्वम् एतादृशाः गुणाः द्रष्टुं शक्यन्ते। तादृशः गुणः अत्र अस्मिन् शब्दे वयं तादृशं गुणं वयं द्रष्टुं शक्नुमः। अस्तु, ततश्च सः यज्ञस्य प्रारम्भं करोति। स्वयं ऋष्यशृङ्गः शान्तया सह दशरथस्य साम्राज्यमागच्छति। अयोध्यातः किञ्चित् दूरे सरयूनद्याः तीरे होमस्य प्रारम्भः भवति। तत्र यज्ञे हविः आहर्तुम् आगताः देवाः ततः उत्तरं विष्णुलोकं गच्छन्ति। किमर्थं विष्णुलोकं गच्छन्ति नाम रावणात् ते भीताः। रावणात् स्वस्य रक्षणं प्रार्थयितुं ब्रह्मलोकं गच्छन्ति। ब्रह्मा च स्वयं किमपि कर्तुम् अशक्तः, नारायणस्य लोकं गच्छति। एवं ब्रह्माणं पुरस्कृत्य सर्वेपि एते देवाः वैकुण्ठम् आगच्छन्ति। तत्र प्रदर्शितमेकं सुन्दरम् उदाहरणं, सुन्दराः शब्दाः एते। तदनु हविराहरणाय धरणौ कृतावरणाः सर्वे गीर्वाणगणाः शतमुख प्रमुखाः चतुर्मुखाय दशमुख प्रताप ग्रीष्मोष्म संक्लोषणम् आवेद्य
तेन सह शरणम् इति शार्ङ्गधन्वानं मन्वानाः नानाविधप्रस्तुतस्तुतयः क्षीराम्बुराशिमासेदुः इति। पश्यन्तु, रावणः कीदृशः? अग्निसदृशः प्रकृते प्रस्तुतकाले दशमुखः रावणः, तस्य प्रतापः एव ग्रीष्म उष्म, तस्य संक्लोषणं, तस्मात् तदातपस्य सहनं कर्तुम् अशक्ताः एते ततः धावन्ति। तत उत्तरं वैकुण्ठं गच्छन्ति इति वक्तव्यं। तत्र भोजेन प्रयुक्तः शब्दः क्षीराम्बुराशिः इति। यदि अग्नेः सकाशात् तापः अनुभूयते, जलस्य निकटं गच्छामः। एवं रावणात् तापम् अनुभवन्तः एते देवाः विष्णोः निकटं गतवन्तः। विष्णुः अस्य शामकः, तस्य शमनं कर्तुं, नाशनं कर्तुं समर्थः इत्येतत् अंशं शब्दद्वारा निरूपयति। तदत्र चम्पूस्वारस्य रावणरूपणं दावाग्निं नाशयितुं महान् मेघः एव अपेक्षितः। तर्हि अल्पः मेघः तत्र न पर्याप्तः। तादृशः कालमेघः कः इति चेत् स्वयं भगवान् महाविष्णुः इति कृत्वा प्रकृते समग्रमपि उदाहरणम् एकस्मिन् सुन्दरे उपमाने निरूपयन् विष्णोः निरूपणार्थं बहून् श्लोकान् अवतारयति। तत्र अयम् अत्यन्तं प्रसिद्धः श्लोकः। संतापग्धं सकलजगतां शार्ङ्गचापाभिरामं लक्ष्मीविद्युल्लसितमतसी गुच्छसच्चायकायं वैकुण्ठाख्यं मुनिजनमनश्चातकानां शरण्यं कारुण्यापं त्रिदशपरिषत् कालमेघं ददर्श। त्रिदशपरिषत्, त्रिदशाः देवाः, देवानां परिषद्गणः विष्णुरूपिणं विष्णुं ददर्श, दृष्टवान्, गणः दृष्टवान्। सः कीदृशः? कालमेघः। अत्र विष्णोः कालमेघस्वरूपं वर्णयितुम् इतराणि विशेषणानि अस्माभिः योजनीयानि भवन्ति। पश्यन्तु, लक्ष्मीविद्युल्लसितं, विद्युल् नाम तडित्, लक्ष्म्याः वर्णः श्वेतवर्णः। लक्ष्मी एव प्रकृते विद्युत्। लक्ष्मीरूपिण्या विद्युता लसितः युक्तः भवति महाविष्णुः कालमेघः। मेघः यदा भवति तदानीं तडित् भवति, तडित् सौदामिनी विद्युत् सा भवति। तद्वदत्र लक्ष्मीः स्वयं वर्तते। अतसी गुच्छसञ्चायकायम्, अतसी इति वृक्षविशेषः, तस्य गुच्छम्, अतसी पुष्पस्य यद्गुच्छं तत्सच्छायकायं, तत्सदृशः वर्णः यस्य वर्तते, कृष्णवर्णः, नीलवर्णः अस्य शरीरस्य वर्तते, तादृशः महाविष्णुः अतसी गुच्छसञ्चायकायः। अनन्तरं शार्ङ्गचापाभिरामः, यदा वृष्टिः भवति अथवा मेघः भवति, इन्द्रधनुः दृश्यते। प्रकृते अस्य धनुः भवति शार्ङ्गनाम। यथा शिवस्य पिनाकः इति धनुषः नाम, एवं विष्णोः चापस्य, चापः नाम धनुः, तस्य नाम भवति शार्ङ्गं। तर्हि शार्ङ्गम् इति नाम्ना भूषितं चापं यः धरति, तेन यः सर्वान् आकर्षति, सः विष्णुः शार्ङ्गचापाभिरामः। स च मुनिजनमनश्चातकानां शरण्यः। पश्यन्तु, अत्र मुनिजनानाम् उपमानं दर्श्यते चातकपक्षिसादृश्येण। चातकपक्षिः इति कश्चन पक्षिविशेषः, यः पक्षिः जलम् अन्यस्मात् स्थानात् न पिबति, केवलं मेघादेव साक्षात् पिबति। प्रकृते मेघस्थाने महाविष्णुः वर्तते, चातकस्थानीयाः मुनिजनाः इत्युक्तौ ये सन्यासिनः, ये परमात्मानं प्राप्तुं तदैकलक्ष्यचक्षुष्काः भवन्ति, तादृशाः। तर्हि ते स्वस्य मनः सर्वदा परमात्मनि स्थापयन्ति। तादृशः अयं परमात्मा, मुनिजनमनश्चातकानां शरण्यः अयं विष्णुः स्वयं कालमेघः। अयं किम् अपां प्रसारकः। अत्र आपः कीदृश्यः? कारुण्यम् एव आपः। यस्मिन् कालमेघे विष्णौ स्वयं कारुण्यमेव आपस्थानीयम्, अपस्थानीयं भवति, तादृशं कालमेघं विष्णुम् एते दृष्टवन्तः इति। अग्निसकाशात्, अग्निसदृशरावणसकाशात् रक्षणं प्राप्तुं जलाधारभूतं विष्णुम् एते प्राप्नुवन्ति इति उपमानं सुन्दरतया ददाति भोजः। तथा उत्तरश्लोकेष्वपि विष्णोः सुन्दरतया निरूपणं दृश्यते। संक्षेपेण अग्रे गच्छामः। क्षीराम्भोधैर्जठरमभितो देहभासां प्ररोहैः कालोन्मीलत्कुवलयदलाद्वैतमापादयन्तम् आतन्वानं भुजकशयने कामपि क्षौमगौरे निद्रामुद्रां निखिलजगति रक्षणे जागरूकाम्। अत्र विष्णुः शेषनागस्य उपरि सुप्तः। शेषः
श्वेतवर्णीयः। कीदृशः इति चेत् क्षौमगौरः दुकूलवत् सः शुभ्रशरीरः, तस्य उपरि शयानः विष्णुः, स तु स्वयं नीलवर्णीयः। तस्य शरीरस्य कान्तिः तथा आसीत्, तस्य भासा कान्त्या क्षीरसमुद्रस्य वर्णः अपि परिणतः जातः। अत्र शयानः इति चेत् सः निद्रां गतः वा इति चेत् तथा न, सः समग्रजगद्रक्षणे जागरूकः, निखिलजगति रक्षणे जागरूकः, तथापि निद्रां योगनिद्राम् अत्र प्रदर्शयति भक्तानां पुरतः इति एकं वर्णनम्। अग्रे पश्यामः। अग्रिमः श्लोकः अस्ति प्रह्लादस्य व्यसनममितं दैत्यवर्गस्य दम्भं स्तम्भं वक्षस्थलमपि निपोर्योगपद्येन भेत्तुं बद्धश्रद्धं पुरुषौपुषा मिश्रिते विश्वदृष्टे दंष्ट्रारोचद्विशदभुवने रंहसा सिंहवेशे इति। अत्र नरसिंहावतारस्य वर्णनं दृश्यते। प्रह्लादस्य अमितमपि व्यसनं सकलमपि आपदं निवारयितुं यः महाविष्णुः स्वयं नरस्य रीतिं पुरुषस्य च रीतिं युगपत् एकत्रीकृत्य नरसिंहवेषं धृतवान्, यश्च दम्भं स्तम्भं च दैत्यवर्गस्य दम्भं तत्र विद्यमानस्य बाह्यस्तम्भं च एवं रिपोः हिरण्यकशिपोः वक्षस्थलं च भेत्तुं योगपद्येन युगपद् एकस्मिन्नेव काले भेत्तुं बहिरागतवान्। तादृशः महाविष्णुः अत्र पुरतः वर्तते। अत्र एकं शब्दस्वारस्यं पश्यन्तु। दंष्ट्रारोचर्विशदभुवने रंहसा सिंहवेशे, नरसिंहावतारे यदा तस्य दंष्ट्राः नाम दन्तः, सः बहिरागतः नरसिंहावतारस्य विशेषणं, तत्र तस्य दन्तकान्तिः तथा विशिष्टा आसीत्। दंष्ट्ररोचिषा समग्राण्यपि भुवनानि आलोकितानि, सर्वेपि लोकाः तेन प्रकाशिताः। इदानीन्तनकाले कदाचित् अड्वर्टैस्मेण्ट् मध्ये पश्यामः, यदि क्लोजअप अथवा कोलगेट टूथपेस्ट अड्वर्टैस्मेण्ट् भवति, दन्ताः प्रकाश्यन्ते चेत् ततः समग्रः अपि बाह्यः परिसरः प्रकाशितः भवति। तादृशम् एकं सुन्दरम् उदाहरणम् अत्र बध्नाति कविः। अस्मिन् श्लोके वीररसः विशेषेण प्रदर्शितः दृश्यते। एतदनन्तरं तादृशं परमात्मानं दृष्ट्वा सर्वे प्रणामं कुर्वन्ति, प्रार्थनां च कुर्वन्ति। नारायणाय नलिनायतलोचनाय नामावशेषितमहाबलिवैभवाय नानाचराचरविधायकजन्मदेश नाभीपुटाय पुरुषाय नमः परस्मै। यः विष्णुः जगद्रक्षणार्थं वामनावतारं धृतवान्, यस्य नाभीपुटे स्वयं भगवान् ब्रह्मा वर्तते, तादृशं प्रति नमस्कारः इति। अयं विचारः बहुषु पुराणेषु दृष्टः वर्तते। तत्र एकं श्लोकं स्मारयामि, भागवते दृश्यते। नतोऽस्म्यहं त्वाखिल हेतुहेतुं नारायणं पूरुषमाद्यमव्ययम् यन्नाभिजातादरविन्दकोशात् ब्रह्माविरासीद् यत एष लोकः। तादृशस्य महाविष्णोः सविधे एते आगताः इदानीं प्रार्थनां कुर्वन्ति। एवं प्रणम्य उत्थितान् एतान् स्तुतिरवमुखरित हरिन्मुखान् हरिहयप्रमुखान् अखिलान् अमरान् अरुणारुणतामरस विलासचोरैः लोचनमरीचि सन्तानैः आनन्दयन् अरविन्दलोचनः स्फुटम् अभाषत। अत्यन्तं गाढतया निरूपणं न करोमि, केचन विशिष्टशब्दाः तेषां परिचयं करोमि। हरिन्मुखाः, आशाश्च हरितश्चताः, हरितः नाम दिशः, एतेषां प्रार्थना रवः शब्दः सर्वासु दिक्षु व्याप्तः। येषां ध्वनिः एवं व्याप्तः तान् अमरान् उद्दिश्य अयं वदति। अस्य वचनस्य पूर्वं अस्य कटाक्षः अपेक्षितः, अस्य दृष्टिरपेक्षितः। अस्य दृष्टिः कीदृशी इति वर्णयितुं एतेन केचन विशिष्टशब्दाः उपयुक्ताः। अरुणारुण तामरस विलासचोरैः, अस्य किरणाः, चक्षुकिरणाः कीदृशाः आसन् इति चेत् चोराः आसन्। किं चोरयन्ति स्म? तामरसस्य विलासं चोरयन्ति स्म। अत्र अयमपि विशेषः, यदा गद्यं पठामः कुत्र पदविभागः कर्तुं न शक्यते, कुत्र विभागः कर्तव्यः इति न भवति, न ज्ञायते सामान्यतया। तथा प्रासादिशब्दैः अत्र योजयति भोजः। अरुणारुणतामरस इत्यत्र अरुणारुणताम् इति कदाचित् प्रयोजनापि भवति। तादृशस्थानानि बहूनि सन्ति, तत्र इदमपि एकं स्थानं। तामरसः नाम कमलं, कमलस्य सौन्दर्यम् अस्य
नेत्राभ्याम् अपहृतम्। अतः अस्य किरणाः चक्षुकिरणाः तामरसविलासचोराः अपि च अरुणारुणरूपाः। अरुणवर्णः नाम लोहितवर्णः, अरुणारुणः नाम अत्यन्तं लोहितः। अनन्तरं लोचनमरीचिसन्तानैः, लोचनं नाम चक्षुः, मरीचिः नाम किरणः। अस्य चक्षुकिरणः तथा आनन्ददायकः आसीदिति। किमर्थमिदं विशेषेण वक्तुम् इष्टवान् नाम सामुद्रिकशास्त्रमिति अवलोकयामः महाभाग्यस्य कानिचन लक्षणानि सन्ति। अयम् अत्यन्तं भाग्यवान्। तत्र शरीरे यदि सप्तसु स्थानेषु रक्तवर्णः भवति सः महाभाग्यशाली इति द्रष्टुं शक्नुमः। पाणिपादतले रक्ते नेत्रान्तौ च नखास्तथा तालुजिह्वाधरोष्ठं च सप्तरक्तः सुखी भवेत् इति लक्षणं। तद्वदत्र चक्षुकिरणाः रक्तवर्णीयाः आनन्ददायकाः आसन् इति कविः बहून् अंशान् बहुभिः शब्दैः ख्यापयति इति अत्र विशेषः। तदनन्तरं विष्णुः तेषां कुशलं पृच्छति। अपि कुशलममर्त्याः स्वागतं साम्प्रतं वः शमिततनुजदम्भाः किन्नु दम्भोलिकेलिः अपि दिशणमनीषा निर्मिता नीतिमार्गाः त्रिदशनगरयोगक्षेमकृत्ये क्षमन्ते। कालः अल्पः अस्ति इति कृत्वा अल्पैः अक्षरैः वर्णनं करोमि। विष्णुः अत्र पृच्छति, इन्द्रस्य यत् वज्रायुधमस्ति तेन भवन्तः रक्षिताः सन्ति वा? एवमेव धिषणमनीषा निर्मिताः, धिषणो नाम बृहस्पतिः देवगुरुः, तेन राजनीतयः याः निर्मिताः सन्ति देवलोके ताभिश्च संरक्षिताः सन्ति वा इति। इत्युक्तौ शास्त्रेण च उभाभ्यामपि रक्षणं भवतां सम्मतमस्ति वा, सम्यक् अस्ति वा इति कुशलप्रश्नः। एतत् कुशलप्रश्नानन्तरं ते उत्तरं वदन्ति। अत्रापि सुन्दरः शब्दः दृश्यते। कुशलानुयोगपुरःसरीम् अमृतासारसरसां सरस्वतीं। भगवतः वाणी एव कर्णयोः अमृतसेचनवदासीत्। तदनन्तरं देवाः निरूपणं कुर्वन्ति। लोके यथा अयोध्या इति राजधानी वर्तते, लङ्का इत्यपि काचित् वर्तते। अत्र पश्यन्तु, भोजः उभयत्रापि नगरी निरूपणकाले प्रथमं शब्दद्वयं समानरूपेण निरूपणं कृतवान्। अस्ति प्रशस्ता जनलोचनानाम् आनन्दसन्दायिषकोसलेषु इति अयोध्या निरूपणे आरम्भः। अस्ति प्रशस्तविभवैर्विबुधैरलङ्घ्या इति अत्र निरूपणं दृश्यते। लङ्का निरूपणस्यापि निरूपणकालेपि समानं शब्दजालं योजयेत् इति अत्र शब्द विशेषः। अत्र लङ्कानगरी तथा वर्तते, रावणेन पालिता, यस्य लङ्घनं कर्तुं स्वयं देवाः अपि न शक्नुवन्ति। प्रशस्तविभवाः भवन्ति विबुधाः देवाः, तैः अपि लङ्घयितुम् अशक्ता लङ्का इति राजधानी सा रावणेन पालिता। सा कथमस्ति इति चेत् माणिक्यमन्दिरभुवां महसां प्ररोहैः तेजस्त्रयाय दिनदीपदशां दिशन्ति सा लङ्का। तेजस्त्रयः, तेजः प्रकाशस्वरूपं, तत्त्रयं नाम लोके प्रसिद्धं। सूर्यः, चन्द्रमाः, अग्निः, एते अत्यन्तं प्रकाशनशीलाः। लङ्कायाः लङ्कानगर्यां तथा सौधनिर्माणं कृतमस्ति। सौधानाम् उपरि, भवनानाम् उपरि भागे सर्वविध मणयः, रत्नानि सर्वाणि तत्रैव सन्ति। माणिक्यरत्नान्येव तत्र सन्ति। माणिक्यानां किरणाः किं कुर्वन्ति? सूर्यं दिनदीपदशां कुर्वन्ति। दिनदीपः नाम दिवाकाले यदि अस्माभिः टार्च् स्थाप्यते, यदि दीपः प्रकाश्यते, सः दीपः प्रकाशनयोग्यः न, नाम तेन प्रयोजनं किमपि नास्ति। तद्वत् लङ्कानगरी सामर्थ्यात् सूर्यः, चन्द्रमाः, अग्निः, ये त्रयः प्रकाशस्य आकरस्थानीयाः ते प्रयोजनरहिताः अभूवन्। तादृशी लङ्का देवैः अपि अलङ्घ्या जाता इति। अग्रिमः श्लोकः तत्रैव वर्णयति। येनां पुराणनगरीं नगरीति सालां सालाभिरामभुजनिर्मितयक्षराजः हेलाभिभूतजगतां रजनीचराणां राजाचिरादवति रावणनामधेयः। अत्र एकं शब्दं व्याख्यातुमिच्छामि। नगरीति सालां, यदि अत्र पदविभागं कुर्मः, नगरी इति साला इति भवति। परन्तु नगरीति साला, नगः नाम पर्वतः, रीतिः यः आयामः नगरस्य, क्षम्यतां, पर्वतस्य यादृशः आकारः वर्तते तादृशः आकारः
अस्य सालः नाम अङ्गणं राजप्रसादस्य प्रकोष्ठादिकं सा भुवनादिकं पर्वतसदृशतया निर्मितमस्ति। यदि रामायणम् अवलोकयामः त्रिकूटपर्वतस्य उपरि लङ्कानगरी भवति, अतः तस्य निर्माणमपि पर्वतशैल्या आसीत् इति द्रष्टुं शक्यते। अस्य निर्माणं तु कृतवान् निर्माणकाले तु आसीत् यक्षराजः कुबेरः, तस्य उल्लेखः अस्मिन् श्लोके दृश्यते। अस्तु, इदानीम् अपरः अत्यन्तं सुन्दरः घट्टः, सुन्दरः इति चेत् शब्ददृष्ट्या निरूपणं तु रावणस्यैव अस्ति, परन्तु शब्द सरणिः सुन्दरी वर्तते। पश्यन्तु, रावणस्य निरूपणं क्रियते। यद्बाहुराहुरसनाजित शस्त्रधाराः दिक्पालकीर्तिमयचन्द्रमसं ग्रसन्ति यद्वैरिणां रणमुखे शरणप्रदाजी नैवास्ति कश्चिदमुमन्तकमन्तरेण। इदानीं तत्र सर्वे देवाः सन्ति, यमः, सूर्यः, चन्द्रमाः, अग्निः, वायुः। अतः एवं प्रत्येकं दर्शयन्तः देवाः निरूपणं कुर्वन्ति इति कृत्वा तत्र अयम् अमुम् इत्यादि शब्दाः द्रष्टुं शक्यन्ते। रावणस्य 20 बाहवः, दशमुखः 20 बाहवः, सः स्वस्य हस्तेषु शस्त्रान् गृहीत्वा देवान् नोदयति, देवानां पृष्ठतः आगच्छति। अत्र उपमा का दत्ता इत्युक्तौ राहुः चन्द्रमसं ग्रहीतुं यथा आगच्छति तथा इति। चन्द्रमसः राहुग्रस्तः भवति चेत् क्लेशः। प्रकृते दिक्पालाः, 8 दिक्पालाः इत्युक्तौ सर्वे देवाः, तेषां कीर्तिमयः यः चन्द्रमाः, कीर्तिरूपः यः चन्द्रमाः, सः रावणेन आकृष्टः। कथं? रावणस्य बाहवः एव राहुरूपाः, तस्य हस्तेषु शस्त्रधाराः, आयुधसरणिः या वर्तते सा रसनरूपा। राहोः रसना यथा उपमानं, रावणस्य बाहु शस्त्राणि यानि सन्ति तानि रसनारूपाणि, तानि देवान् गृह्णन्ति। तस्य सामर्थ्यं कथमस्ति? सः यदि रणाङ्गणं प्रविशति, तेन सम्मुखीकृतानां कृते शरणं कः दातुं शक्नोति? नाम स्वयम् अन्तकः। इत्युक्तौ सः अवश्यं यमलोकं गच्छति इति, कोऽपि सस्य शरणं दातुं न शक्नोति इति अत्र अनेन शब्दविन्यासेन ख्यापयति। अन्तकः इत्युक्तौ यमः केवलम् अस्य शरणं दातुं शक्नोति इत्युक्तौ अयं यमलोकं गच्छेत् इत्युक्तौ रणाङ्गणे अनेन सम्मुखीकृतानां मरणं निश्चितं, तादृशः अयं समर्थः इति वर्णयति। इतः परम् अत्यन्तं सुन्दरं स्थानमस्ति। वाल्मीकिः रामायणे एकमेवं श्लोकं ददाति। नैनं सूर्यः प्रतपति पार्श्वे वाति न मारुतः चलोर्मिमाली तं दृष्ट्वा समुद्रोऽपि न कम्पते। स्वयं सूर्यः, वायुः, वरुणः किं चन्द्रमाः, अनन्तरं समुद्रः, एते सर्वेपि तस्मात् बिभ्यति इति निरूपणमस्ति। इदमेकम् अणुपरिमाणकं शब्दमादाय कथम् इदमेकं न्यूक्लियस् आदाय विस्तारतया निरूपणं करोति इति पश्यामः। गद्यभागः। सोऽयं कदाचित् क्रीडाधराधरम् आरुह्य सावरोधवधूजनः चरणाभ्यां सञ्चरेत चेत् आगमिष्यति आगः इति अनाविष्कृतातपः भयेन भगवान् सहस्रभानुरपि सङ्कुचितभानुरेव तत्सानुनि नूनं संश्रयते इति। पश्यन्तु, सूर्यस्य एषा स्थितिः। यदि रावणः स्वस्य अवरोधवधूजन सहिततया गच्छति, अवरोधो नाम अन्तःपुरं, स्वस्य पत्नीभिः सह यदि कदाचित् क्रीडितुम् इच्छति, एकं धराधरं गच्छति। धराधरो नाम पर्वतः। तर्हि पर्वतस्य उपरि यदि गच्छति, तत्र आतपः न स्यात्। यदि आतपः स्यात्, सूर्येण अपराधः कृतः इव स्यात् इति। आगः नाम अपराधः। तर्हि यदा रावणः पत्नीभिः सह तत्र गच्छति, तदानीं तदुपरि पर्वतस्य उपरि अहं गच्छामि चेत् मम अपराधः स्यात्। अतः अपराधः मा भूत् इति कृत्वा स्वस्य आतपं न्यूनीकृत्य सञ्चरति। कुत्र सञ्चरति? पर्वतस्य उपरि न सञ्चरति, पर्वतस्य अधोभागे सानुनि निम्नप्रदेशेषु सञ्चरति सूर्यः। वयं सूर्यस्य आतपः अस्ति इति भयेन बहिर्न गच्छामः। अत्र सूर्यः मम अपराधः स्यात् इति तत्र अधः गच्छति। एवं रूपेण नैनं सूर्यः प्रतपति इति एकं शब्दमादाय विस्तरेण वर्णयति। अग्रे चन्द्रमाः रावणस्य एकं प्रसारक्षणं प्राप्तुं कथमिच्छति इति निरूप्यते। एष मृगाङ्गोऽपि मृगयायास परिश्रान्ति विश्रान्त्यै ससम्भ्रमं नमज्जन परिवृते
गृहाभिमुखे दशमुखे तत्रत्य विचित्रतर शातकुंभस्तंभाग्र प्रत्यग्र प्रत्युक्त स्फटिक शिला शालभंजिका पुंजकरतल कलित निजोपलोमय कलशमुखाद अच्छाच्छाम अविच्छिन्नधाराम अंबुधाराम निजकराभिमर्शाद आपादयन् तस्य प्रसाद विशुनानां शुनासीर चिरकांक्षितानां विंशतिविध वीक्षणानां क्षणमात्रं पात्रं भवति। अत्यन्तं बहुभिः शब्दैः अत्र विन्यासः दृश्यते। एतादृशी गद्यशैली अत्र भोजस्य विशेषः इत्येव वक्तुं शक्नुमः। अग्रे सुन्दरकाण्डेष्वपि सर्वेषु काण्डेषु वर्तते, सुन्दरकाण्डे विशेषेण द्रष्टुं शक्नुमः। पश्यन्तु, अत्र रावणः यदि स्नानगृहम् आगच्छति, तस्य स्नानगृहं यदि वर्तुलाकारमस्ति इति चिन्तयामः, तत्र स्नानगृहस्य पार्श्वे सालभञ्जिकाः स्थापिताः, पुत्थलिकाः, अप्सररूपिण्यः पुत्थलिकाः। तासां पुत्थलिकानां हस्ते कलशं वर्तते। पश्यन्तु, तत्रत्य विचित्रतर शातकुंभ स्तंभाग्र प्रत्यग्र प्रत्युक्त स्फटिकशिलाशालभञ्जिका। सर्वेषु स्तंभेषु पुत्थलिकाः स्थापिताः। पुत्थलिकानां हस्ते इदानीं कलशाः सन्ति। ते च कलशाः कीदृशाः इत्युक्तौ शिलातल किम् अत्यन्त बहुमूल्ययुक्त मणिभिः निर्मिताः। तत्र चन्द्रमाः किं करोति, स्वस्य किरणैः अत्यन्तं शुद्धाम् अविच्छिन्नधाराम् अम्बुधारां स्थापयति। यदि ताः आपः अत्यन्तं शीतमय्यः अत्र पुत्थलिकानां करद्वारा आगच्छन्ति, तर्हि तेन तृप्तः रावणः एकदा एवं पश्येदिति। तस्य अनुग्रहः चिरकालं भवतु इति न, एकं क्षणं पश्यति चेत् सः पर्याप्तं। 20 वीक्षणानि, दशमुखाः नाम 20 चक्षुंषि, 20 चक्षुषु एका दृष्टिः पतति चेत् पर्याप्तं। राज्ञः कृपादृष्टिः यथा प्राप्तम् ईश्वरे जनैः, तद्वदयम् एकं क्षणमपि पश्यति चेत् पर्याप्तम् इति चिन्तयित्वा एवं सर्वं कृतवान् प्रसादविशुना। अत्र इतोपि एकं काण्ट्रास्ट्, अन्य एकः विशेषो नाम, इदं वीक्षणं स्वयम् इन्द्रः अपि प्राप्तुमिच्छति। इच्छति केवलं, सः न प्राप्तवान्। शुनासीर चिरकाङ्क्षिताः, शुनासीरो नाम इन्द्रः, सोऽपि बहुकालात् रावणस्य प्रसाददृष्टिः मम भवतु इति चिन्तयन्नस्ति, केवलं न प्राप्तवान्। अतः अहं तथा वा प्रयत्नं करोमि इति चन्द्रमसः स्थितिः। अग्रे वायोः स्थितिं पश्यन्तु। तेन पुलस्त्यनन्दनेन सङ्क्रन्दननन्दनात् स्वमन्दिर उद्यानम् आनीतस्य मन्दारप्रमुखस्य वृन्दारकतरुवृन्दस्य बन्दीकृत सुरसुन्दरी नयन इन्दीवरद्वन्द्वाच्च करारविन्दकलित कनककलशाच्च मन्दोष्णं स्यन्दमानैरम्बुभिः जम्बालित आलवालस्य पचेलिमानामपि कुसुमानां पतनभयमाशङ्कमानाः पवमानाः परिस्पन्दितुम् अपि प्रभवः न भवन्ति। मरुतः बहुवचनेषु प्रयुक्तं 7 मरुतः सन्ति। पश्यन्तु, रावणः इन्द्रं पराजित्य तस्य वनात्, सङ्क्रन्दनः नाम इन्द्रः, तस्य नन्दनवनात् बहून् वृक्षान् आनीतवान्। तत्र केवलं ये वृक्षाः लभ्यन्ते तान् अत्र आनीतवान्। वृक्षान् आनीतवान्, वृक्षाणां पालनार्थं अप्सरगणानपि आनीतवान्। इदानीं सुरसुन्दर्यः अनेन बन्धीकृताः। इदानीं बन्धीकृतानां सुरसुन्दरीणाम् अश्रूणि चक्षुषि अश्रूणि सन्ति। यदा ते अत्र आगताः, ताभिः सुरसुन्दरीभिः एतेषां वृक्षाणां पालनं कर्तव्यं, वृक्षपालनार्थं जलसेचनं कर्तव्यं। तर्हि हस्ते कलशं स्वीकृत्य जलस्य स्थापनं कुर्वन्त्यः सन्ति। कलशे शीतजलमस्ति, परन्तु दुःखमस्ति अन्तः। तद् दुःखम् उष्णजलरूपेण, अश्रुः किञ्चित् उष्णं भवति, तद् उष्णबिन्दुरपि पतन्नस्ति। तर्हि अत्र किं भवति, सस्य सन्निकर्षात् प्राक् उष्णजलं शीतजलम् उभयमपि मिश्रीकृत्य मन्दोष्णजलं जायमानं। तथा मन्दोष्णं स्यन्दमानैः अम्बुभिः आलवालं, वृक्षस्य अधोभागे यद् निर्मितं भवति, पाति इत्यादि शब्दैः वयं वदामः, तत्र पङ्कः जातः। इदानीं पङ्कः जातः इति कृत्वा तेषु वृक्षेषु पतनोद्युक्तानि पुष्पाणि यानि सन्ति, कुसुमाः पतन उद्युक्ताः इत्युक्तौ इदमिदानीम् उत्पन्नं कुसुमं तु न पतति, परन्तु येषां कालः जातः इदमिदानीं पतितुं शीलाः, ते यदि पतन्ति तर्हि रावणः तर्जयति।
इति भीत्या वायुः मन्दं मन्दं चलति। यदि वेगेन गच्छामि चेत् कुसुमः पतेयुः रावणस्य क्रोधः स्यात्। तमाभूदिति कृत्वा वायवः सप्तमरुतः ते मन्दतया चलन्ति इति वायोः भयम्। एवं रूपेण सूर्यः न प्रतपति, मारुतः न वाति। अन्यदेकं पश्यन्तु, चलोर्मिमाली तं दृष्ट्वा समुद्रोऽपि न कम्पते। यस्य समुद्रस्य स्वभावः एव ऊर्मिभिः कम्पनं, सः कम्पनमेव त्यक्तवान्। यस्य स्वरूपमेव वहनं, सः मारुतः मन्दं चलति। तथा वयं सर्वेपि भीताः स्मः इति निरूपणं। किमर्थं यदा वर्णनं कृतं नाम वाल्मीकिना दत्तम् एकम् अंशम् आदाय विस्तरेण निरूपणं गद्यभागे कृतवान् इति दर्शयितुम्। अस्तु, रावणस्य वर्णने एव कालः जातः। अन्ते एकं विशेषणं दृश्यते। इतोपि एकम् अग्नेः अवस्था का इति इदमेकं वर्णयामि। अग्निः एतावता सर्वैः कर्मनिष्ठैः पूजितः। सर्वेपि जनाः अग्निं वैश्वानरं पूजयन्तः यज्ञयागादिषु योजितवन्तः। यदि यागे वयं हवींषि दद्मः, अग्निः हुतं वहति देवान् प्रति, अतः सः हुतवहः। अयं शब्दः यौगिकः शब्दः। यदि सामान्यतया शास्त्रं जानीमः एतत् अवगन्तुं शक्नुमः। यौगिकः शब्दः रूढशब्दः इति व्यत्यासः अस्ति। यदि केवलं जनाः आह्वयन्ति बहवः, तर्हि तत् रूढी। अवयवशब्दैरेव यदि अवयवशक्तिः यत्र भवति स च यौगिकः शब्दः। प्रकृते वह्निः वस्तुतः हुतवहः, परन्तु प्रकृते रावणः तथा कृतवान्, सर्वत्र यागादीनां नाशनं कृतवान्। तर्हि अत्र इदानीं केवपि हविंशेव न यच्छन्तः सन्ति। हविर्दानमेव नास्ति चेत् तस्य वहनं कुत्र? अतः हुतवहः इति शब्दः इदानीं स्वस्य यौगिकत्वं त्यक्त्वा केवलं रूढिशब्दः जातः। तस्य नाम केवलम् अस्ति हुतवहः इति। अतः स्वस्य मुख्यं कार्यं परित्यज्य पावकः अग्निः किं कुर्वन् अस्ति? प्रकृते रावणस्य गृहे तस्य पाकशालायां पौरोगवधुरं धत्ते। पौरोगवः नाम यः हेड् कुक्, पाक अध्यक्षः भवति, तादृशं स्थानं प्रकृते अग्निः धरति इति निरूपणम्। एवं देवानां स्थितिरस्ति चेत् सामान्यानां का अवस्था? अतः तादृशं रावणं संहर्तुं स्वयं भगवान् नारायणः भुवम् आगच्छेदिति प्रार्थयितुम् एते आगताः। तत्प्रति विष्णुः प्रतिवचनं वदति, अवश्यमहं मनुष्यरूपेणैव जन्म प्राप्नोमि, यतः इदानीमेव तस्य नाशनं कर्तुम् अहं शक्नोमि। परन्तु यदि तथा करिष्यामि, ब्रह्मणः वचनं मोघीकृतं भवति, नष्टं व्यर्थं भवति। तद्यथा अमोघं स्यात्, तस्य अमोघीकरणार्थमहं मनुष्यरूपेणैव, अपि च पुत्रीयन् कश्चन वर्तते लोके, पुत्रः मम भवतु इति इच्छुकः दशरथः। सः पुत्रकामेष्टि यागे रतः, तस्य इच्छा च पूर्णा स्यात् इति कृत्वा तस्य पुत्ररूपेण अहं जन्म प्राप्नोमि इति प्रतिवचनं वदति। प्रतिवचनं दत्वा सः अन्तर्भूतो भवति। तदनन्तरं देवाः अपि बहुषु योनिषु स्वस्य स्वस्य अवतरणं कुर्वन्ति। स्वयं ब्रह्मा जाम्बवद्रूपेण अवतरति, अन्ये देवाः अवतरणं कुर्वन्ति। तदनन्तरं प्रजापतिः अग्निद्वारा पायसं प्रेषयति। पायसञ्च अग्नितः यज्ञात् यदा बहिरागच्छति दशरथः, पायसं विभज्य स्वपत्नीभ्यः ददाति। पत्न्यश्च पायसं स्वीकृत्य गर्भं धरन्ति। एवं रूपेण कथा चलति। मया चिन्तितं बालकाण्डस्य कदाचित् अर्धभागं वा अत्र सरसतया वर्णयितुं शक्नोमि इति, परन्तु आचार्य 45 पर्यन्तम् क्षन्तव्यः। इदानीं केवलम् एकः भागः निरूप्यते। गर्भोत्पत्ति निरूपणं कथं भोजः करोति। गर्भोत्पत्ति क्रमः इत्युक्तौ यदा कौसल्या गर्भं धत्ते तदानीं कथं तस्याः रूपं भवति इति। आपाटवात् केवलमङ्गकानां मनोज्ञकान्तेर्महिषीजनस्य शनैः शनैः प्रोज्झितभूषणानि
चकाशिरे दौहृतलक्षणानि इति। यागं समाप्य सर्वे स्वस्य स्थानमागच्छन्ति। ततः षण्मासादिकालम् अतीत्य कौसल्या प्रथमतया गर्भं धत्ते। यदा सा गर्भं धरति दौहृदलक्षणानि दृश्यन्ते। दौहृदं नाम गर्भिण्यवस्था एव। हृदयानां द्वयं हृदयम्, एकं स्वस्य हृदयम्, अन्यत् गर्भस्य हृदयं। तर्हि द्विहृदया गर्भिणी, अतः दौहृदम् इत्युच्यते। तानि लक्षणानि द्रष्टुं प्रारब्धानि। तानि लक्षणानि कथम् आसन्? मन्दमन्दमपयद्वलित्रया गाधता विषय नाभिगह्वर कोसलेन्द्र दुहितुश्चनैरभूत् मध्ये यष्टिरपि दृष्टिगोचरा। इदानीं सौन्दर्यस्य प्रतीकमिति यत् चिन्तयामः सामुद्रिकशास्त्रादिदृष्ट्या, सौभाग्यदृष्ट्या च इदं द्वयम् अन्तर्भवति। अनुदरी कन्या इत्युच्यते। इत्युक्तौ यस्याः मध्यभागः नाभिभागः लघु वर्तते। कौसल्या तथा सुन्दरी आसीत्। अपि च तस्याः उदरे वलित्रया आसीत्। वलिः नाम उदरभागे चर्मणः पटनम्। अत्र 3-fold यदि भवति गर्भभागे स्त्रीणाम् उदरभागे, तत् महाभाग्यस्य लक्षणं। सा महाभागा, सौभाग्यशालिनी कौसल्या। एतावत्पर्यन्तं सा कृशा आसीत्। कृशा आसीत् इत्युक्तौ सौन्दर्य अनुकूलतया आसीत्। इदानीं गर्भः अन्तः आगतः इति कृत्वा तद् 3-fold उदरभागे यत् चर्मव्यवस्था आसीत्, सा इदानीं मन्दमन्दमपयत्, गतवत्। नाभिगह्वरा सा गाधता विषयम् आगता। सा अत्यन्तं सूक्ष्मा आसीत्। मध्यभागः उदरभागः द्रष्टुमेव न शक्यते स्म, दूरात् न द्रष्टुमेव न शक्यते स्म। इत्युक्तौ सौन्दर्यस्य प्रतीकमेव। परन्तु इदानीम् अन्तः गर्भमस्ति इति कृत्वा तस्य मध्ययष्टिः, कौसल्याः मध्यभागः दृष्टिगोचरः जातः इति एकं विषय वर्णनम्। इदानीं यदा कृशा आसीत् कौसल्या, तस्याः उदरभागः न्यग्रोधपत्रसमः आसीत्। न्यग्रोधवृक्षस्य पत्रं यथा सूक्ष्मं भवति तद्रेषा सूक्ष्मा आसीत्। इदानीं तु गर्भम् अन्तः अस्ति इति कृत्वा सा अवस्था गता। इदानीं सा न्यग्रोधपत्रसदृशी न दृश्यते। तथापि तस्य उदरं न्यग्रोधपत्रसममेव दृश्यते। किमर्थमिति चेत् इदानीं तत् विष्णोः स्थानं। विष्णुः वटपत्रशायी। न्यग्रोधपत्रसमतां क्रमशः प्रयाताम् अङ्गीचकार पुनरप्युदरं कृशाङ्ग्याः। किमर्थम्? इदानीं विष्णुः तत्र आगतवान्। दशमुखरूपी उरगः सर्वान् इदानीं विषेण पीडयन्नस्ति। तादृशं विषं निवारयितुं जीवातुभूतं, जीवातुः नाम एकम् औषधं। यदा सर्पक्षतिः भवति तदानीमेव तद् औषधं दीयते। तादृशरूपेण विष्णुः अत्र उदरं प्रविष्टवान्। अतः विष्णोः स्थानमिति कृत्वा इदानीं बृहदपि उदरं न्यग्रोधपत्रसममेव आसीत् इति। अन्तिमम् एकं विशेषणं, मध्यं तनुत्वात् अविभाव्यमानम् आकाशमासीत् असितायताक्ष्याः। गर्भोदये विष्णुपदापदेशात् कार्श्यं विहायापि विहाय एव। विहायः नाम आकाशः। सा पूर्वं कृशा आसीत् इति कृत्वा तद् नैव दृश्यते स्म। तर्हि आकाशवत् आसीत् तस्याः उदरभागः, शरीरम्। इदानीं बृहज्जातं गर्भकारणात्, तथापि तत् स्थानं विहायः एव। विहायः इत्युक्तौ आकाशः। अत्र विष्णुपदम् इति समानः शब्दः। अमरकोशे यदि पश्यामः, वियद्विष्णुपदं वा तु पुंसाकाशविहायसि इति अस्ति। इदानीं विष्णोः तत् स्थानं खलु। अतः आकाशसाम्यम् आकाशशैल्या नास्ति चेदपि विष्णोः स्थानत्वेन तत्र आसीत्। एवं रूपेण गद्यपद्यमय शैल्या अत्यन्तं सुन्दरतया चम्पोः निरूपणमस्ति। पूर्वं तु चिन्तितं बालकाण्डम्, अयोध्याकाण्डं, सुन्दरकाण्डं च वर्णयितुम् अस्मिन् सत्रे शक्नोमि इति। परन्तु चम्पू स्वारस्यं तथा वर्तते। अतः इतः परेष्वपि सत्रेषु क्रमेण निरूपणं कर्तुम् इच्छामि। अत्र अवकाशं दत्तवद्भ्यः सर्वेभ्यः मित्रेभ्यः धन्यवादाः। अत्र आगत्य आध्यक्षमूढ्वा अस्माकं मार्गदर्शनं ये कुर्वन्ति तेभ्यः अपि विजयकुमारन् वर्येभ्यः सादरं प्रणामान् वितीर्य विरमामि। धन्यवादः। धन्यवादाः भोजराजमित्र। अत एव स्यात् सङ्गः कस्य हि न स्वदेत मनसे माद्वीकमृद्वीकयोः इत्यादि वाक्यानि चम्प्वाः विषये श्रूयन्ते। तादृशं चम्पूवर्णनं श्रुत्वा कस्य वा मनः न मोमुद्येत।
सर्वस्यापि मुद्यते इति सर्वे वयम् आनन्दं प्राप्तवन्तः। सम्प्रति अहं सभाध्यक्षान् विजयकुमार वर्यान् प्रार्थये यत् स्वीय आशयान् कथयन्तु इति। नमः सभायै। सर्वेभ्यः नमस्कारः। अस्मिन् कार्यक्रमे त्रयी इति टीम् त्रयी इत्यनया अनया संस्थया अथवा अनेन गणेन वाङ्मयभारती मालिका इति नाम्ना आरब्ध व्याख्यानमालायाः तृतीयमिति भवद्भिः आरम्भे कथितमिति मन्ये। चम्पूस्वारस्यम् इति विषयं स्वीकृत्य अत्र विषयस्य उपस्थापनं कृतवान् आचार्यः भोजराजः, विद्वान् भोजराजः। एवम् एतस्य कार्यक्रमस्य किं वदति सूत्रधारः मम प्रियछात्रः रवि गोपालभट्टः। अत्र परिचयकर्तृरूपेण उपस्थितः गणेशः, एवम् आचार्यः महाबलेश्वरभट्टमहोदयः, इतरेपि अत्र उपस्थिताः सर्वेपि विद्वांसः, छात्राः, सर्वेभ्यः नमो नमस्कारः। अयम् आशयः बहु समीचीनः। कमपि विषयं स्वीकृत्य तस्य आस्वादनरूपेण तस्य उपस्थापनमिति अनन्तस्य विषयः। यदा वयं वदामः रात्रिरेवं विरंसीदिव, कथं घण्टा समयः गतः इति अहमपि न जानामि। अहमपि तस्य आस्वादनं कृतवान्। अत्यन्तसुन्दरया रीत्या स्पष्टतया आस्वादनयोग्यरूपेण अस्माकं विद्वान् भोजराजः विषयस्य उपस्थापनं कृतवान्। तद् अहं चिन्तितवान्, अपि च मध्यं तनुत्वात् अविभाव्यमनम् आकाशमासीत् असितायताक्ष्याः इति कृत्वा गर्भोदयपर्यन्तम् उक्त्वा त्यक्तवान्। प्रसूतिः न अभवत्। तर्हि गर्भोदये विष्णुवदावदेशात् कार्श्यं विहाय अपि विहाय एव इत्युक्त्वा तद् वस्तुतः तदहं पूरयामि। उच्चस्थे ग्रहपञ्चके सुरगुरौ सेन्दौ नवम्यां तिथौ लग्ने कर्कटके पुनर्वसुयुते मेषं गणे भूषणे निर्धग्धुं निखिला पलाशसमितो मेध्यादयोऽप्यारणे आविर्भूतमभूतपूर्वमपरं यत्किञ्चिदेकं महा इति रामस्य विष्णुः आविरभूदित्याह इति तत्र अस्ति। तर्हि एतावदुक्त्वा पुनः विष्णोः अवतारश्लोकः अपि तत्र यदि विना पठित्वा गच्छामः चेत् किञ्चित् अपूर्णमिव भासते इति कृत्वा तं श्लोकं अहं योचितवान्। अथ रामाभिधानेन कवे सुरमयनिर्गरः अलंचकार कारुण्यात् रघूणाम् अन्वयं हरिः इति तत्र अग्रे पुनः तं विषयम् अग्रे गच्छति इति विषयः। बहु समीचीनतया अस्य प्रतिपादनम् अभवत् इति अत्यन्तम् आनन्दस्य विषयः। वस्तुतः संस्कृतसाहित्ये तु अत्यन्त आधुनिक कारण संस्कृतसाहित्य इतिहासः इति अत्यन्तं पुरातनः। तत्र नवनूतनः प्रकारः अस्ति चम्पूसाहित्यमिति। तर्हि संस्कृतवाङ्मये वस्तुतः किञ्चित् नूतनत्वम् आवहति चम्पूकाव्यसरणी इति सम्प्रदायः। अस्य वैशिष्ट्यं किञ्चित् आरम्भे उक्तवान्। वस्तुतः तस्य विषयः सः नासीत् पूर्णं, कारणं तत्र सः वक्तुं गच्छति चेत् पुनः अपरं विषयं तत्र प्रतिपादयितुं न शक्नोति। अध्यक्षः तु निरङ्कुशः, अध्यक्षस्य चिन्ता नास्ति तथा। तर्हि एवं पश्यन् अस्मि। तत्र एते वस्तुतः एतस्य वाक्यमपि तत्र उद्धरणं कृतवन्तः। सप्तमशताब्दौ आचार्यदण्डी तस्य वाक्यं तत्र गद्यपद्यमयी काचित् चम्पूरित्यभिधीयते इति दण्डिनः तदुक्तं। वस्तुतः सेवेन्त् सेञ्चुरी इति तस्य कालखण्डः। परन्तु मम कदाचित् आश्चर्यं भवति, 7th सेञ्चुरी मध्ये वस्तुतः दण्डी कथयति चम्पूविषये, चम्पू इति। परन्तु वयम् अग्रे गच्छामः चेत् वयं
AD 915 तत्र त्रिविक्रमभट्टस्य नलचम्पू इति चम्पूकाव्यमेव प्रथम चम्पूकाव्यमिति वयं पश्यामः। तर्हि तत् किञ्चित् अद्भुतमस्ति। दमयन्ती कथा इत्युच्यते त्रिविक्रमभट्टस्य। तदेव चम्पूकाव्येषु प्राचीनतमग्रन्थः इति सृष्टिः इति भासते। तर्हि AD 7 मध्ये आचार्यदण्डी चम्पू इति शब्दस्य प्रयोगं कृत्वा अनन्तरं 200 वर्षानन्तरं वस्तुतः तद् दमयन्ती कथा इति अथवा नलचम्पू इति दृश्यते इति तद् किञ्चित् एक पसिल् अस्ति तत्र इति। अहमपि तस्मिन् विषये अधिकं न जानामि, परन्तु कदाचित् मम एवम् एक चिन्तनविषयः। तदनन्तरं पुनः 959 मध्ये AD 995 मध्ये सोमदेवस्य पुनः यशस्तिलकचम्पू इति तत् पुनः अग्रे आगतमिति वयं पश्यामः। परन्तु यदा दशमशताब्दौ यदा वयम् AD दशमशताब्दौ CE इति तत्र ततः आरभ्य 15, 16, 17 शताब्दी पर्यन्तं वयं वस्तुतः पश्यामः चेत् चम्पू रचना संप्रदायस्य अत्यन्तं विकासः दृश्यते। अनन्तरं अयं महोदयः आरम्भे उक्तवान् वस्तुतः अयं सम्प्रदायः तु नवीनसम्प्रदायः इति नास्ति। कारणम् एतद् अस्माकं वेदकालात् आरभ्य गद्यपद्यमयलेखनस्य सम्प्रदायः तु अस्त्येव। तद् यदा वयम् ऐतरेयब्राह्मणस्य हरिश्चन्द्रोपाख्यानं पश्यामः तत्र एतद् वयं द्रष्टुं शक्नुमः अयं सम्प्रदायः। एवमेव कठोपनिषदि यम नचिकेत संवादः इत्यत्रापि वयं अयं सम्प्रदायं वयं इदं सम्प्रदायं वयं द्रष्टुं शक्नुमः। एतद् विहायापि विष्णुपुराणसाहित्यमपि पश्यामः। विष्णुपुराणे वा भागवतपुराणे वा सर्वत्र पद्यैः सह गद्यभागस्य प्रयोगः इति तु दृश्यते एव। कारणम् अयं सम्प्रदायः तु अस्त्येव। गद्यकाव्येषु अपि गद्यमुल्कलिकाप्रायं पद्यगन्धीति च द्विता इति तत्र कश्चन विश्वनाथ कविराजस्य उल्लेखः अपि तत्र दृश्यते। अनन्तरं यत्र सरस्वतीकण्ठाभरणे भोजराजेनैव इदम् उक्तमस्ति। गद्यमुल्कलिकाप्रायं पद्यगन्धीति च द्विता इति तत्र अस्ति। एवं भिन्नभिन्नसन्दर्भेषु वयम् एतत् द्रष्टुं वयं शक्नुमः। एवम् अस्मिन् कालखण्डे किं वदामः दशमशताब्दीतः आरभ्य 16-17 शताब्दीपर्यन्तं वस्तुतः अस्य साहित्यप्रकारस्य लेखनप्रकारस्य विकासः इति अस्ति। अहं केरलतः उपविश्य वदन् अस्मि, तेन कारणेन तस्य किञ्चित् सम्बन्धः अपि अत्र उल्लेखितुम् अहम् इच्छामि। केरलेषु भवन्तः जानन्ति कूडियाट्टम्, अनन्तरं कूत् इति अस्ति, पाठकम् इति अस्ति। कूडियाट्टम् इति वस्तुतः एक उत्तम कलाप्रकारः, क्लासिकल् ड्रामा मेथड् अस्ति। तद्विहाय गद्यपद्यमिश्रशैली मध्ये किञ्चित् हास्यरसप्रधानं कथाकथनसम्प्रदायः केरले अस्ति। तत् कूत् इत्युच्यते, कूत् इति नाम्ना प्रसिद्धमस्ति। कूडियाट्टम् इति रङ्गकला अस्ति। अत्र सर्वत्र चाक्यार् इति उच्यते। चाक्यार् इति अत्र यः नटनं करोति, यदा भवतां कर्णाटकेषु यक्षगानमिव अपरः क्लासिकल् एतदस्ति, किं वदामः, मार्गी सम्प्रदायः अस्ति। तत्र वयम् एतत् द्रष्टुं शक्नुमः। ते वस्तुतः केरलेषु एषा चम्पू कथाकथनशैली या अस्ति तस्याः प्रचारः वस्तुतः एतैः चाक्यार् जनैः वस्तुतः केरले तु प्रचलिता जाता इति। कारणं तेषां अत्र चम्पू इत्यपि उच्यते, प्रबन्ध इत्यपि उच्यते। तत्र नामद्वयमस्ति, चम्पू प्रबन्धम् इति। प्रबन्धम् इति अपि उच्यते। अत्र गद्यपद्यमिश्रकाव्यम् इत्यर्थे चम्पू इत्यपि उच्यते, प्रबन्धम् इति उच्यते। तादृश बहु चम्पू सम्प्रदायः अत्र मलयाळ संस्कृत मणिप्रवाळ भाषायामपि चम्पू अत्र अस्ति।
मणिप्रवाळ इति भाषा संस्कृतयोगो मणिप्रवाळः इति मलयाळभाषा अनन्तरं संस्कृतभाषा इति मिश्रणं कृत्वा तदपि अस्ति। उण्णियच्चिचरितम् इत्यादि कदाचित् तद् सर्वे न जानन्ति। तादृश चम्पू रचनाः अत्र केरलेषु वयं द्रष्टुं शक्नुमः। ईवन् यदा वयं प्रक्रिया सर्वस्वस्य कर्ता नारायणीयस्य कर्ता मेल्पतूर् भट्टपादैः कृत चम्पूकाव्यानि अपि दृश्यन्ते। अत्र केरले अस्ति यात्रा चम्पू इति यात्राप्रबन्ध इति उच्यते। यात्राप्रबन्ध इति उच्यते, तत्र यात्रावर्णनं भवति तत्र। तादृश चम्पूकाव्यानि अपि अत्र सन्ति। अनन्तरं महोदयेन उक्तं वस्तुतः इयं शैली अस्ति, सा तु मिश्रशैली, तस्य अत्यन्त आकर्षणं भवत्येव। तेन कारणेनैव एतद् भोजः एव स्वयमेव गद्यानुबन्धरसमिश्रितपद्यसूक्तिर्हृद्या हि वाद्यकलया कलितेव गीति इति स्वयम् आचार्यः उक्तवान्। गद्यावली पद्य परंपरा च प्रत्येकमप्यावहति प्रमोदं हर्षं प्रकर्षं तनुते मिलित्वा द्राग् बाल्यतरुण्यवतीव कन्या इति जीवन्धर चम्पू इति अस्ति। जीवन्धर चम्पू इत्यत्र हरिश्चन्द्रेण रचिता। कश्चन हरिश्चन्द्रः इति तस्य रचयिता। सः कथयति जीवन्धर तत्र कथयति, अर्थात् गद्य पद्यमेलनेन यद् आस्वादनं भवति तद् वस्तुतः द्राक्षा तथा मधु मिश्रणमिव। तदेव गद्यावली पद्यपरम्परा च प्रत्येकमप्यावहति प्रमोदं हर्षं प्रकर्षं तनुते मिलित्वा कथं भवति, द्राक् बाल्यतारुण्यवतीव कन्या। अर्थात् तत्र एवमस्ति, बाल्यमपि अस्ति तारुण्यमपि अस्ति। या कन्या भवति तद् एकत्र आगतमिति। बाल्यावस्था तु न गता, तारुण्यमपि आरभते इति सा अवस्था मध्ये यद्भवति तादृशं सौन्दर्यम् अत्र आनन्दं ददाति चम्पू काव्यानि, आनन्दं ददाति चम्पू काव्यमिति अयं जीवन्धर चम्पू मध्ये एतस्य विवरणमपि द्रष्टुं शक्नुमः। यदा विश्वगुणादर्श चम्पू इति अस्ति खलु, प्रसिद्धमस्ति। वेङ्कटाध्वरी इति सा आदत्ते हि तयो प्रयोगे उभयोरामोदभूमोदयं संग कस्य हि न स्वदेत मनसे माध्वीगमृद्वीकयोः इति वेङ्कटाध्वरी महोदयस्य इदं वाक्यमपि अत्र बहु प्रसिद्धमस्ति। अर्थात् तस्य आस्वादनस्य वर्णनं। महाकाव्यानां प्रभावः तु चम्पूकाव्येषु तु अस्ति एव। कारण चम्पूकाव्यलक्षण महाकाव्यलक्षणानि बहुत्र यदा वयं नगरार्णव शैल ऋतु इत्यादि महाकाव्यवर्णनम् इति अस्ति खलु, तत्र लक्षणानि, तानि लक्षणानि अत्र नायकप्रशस्ति इत्यादि इत्यादि महाकाव्यलक्षणानि वयं चम्पूकाव्येषु द्रष्टुं शक्नुमः इत्यस्य आशयः। महाकाव्यानां प्रभावः चम्पूकाव्येषु दृश्यते इति तस्य आशयः। एवं वयं पश्यामः चेत् आहत्य एषा शैली या अस्ति, सा शैली वस्तुतः अत्यन्त आस्वादन अस्ति। मदालसचम्पू वा भवतु, यशस्तिलकचम्पू वा अथवा भरतेश्वराभ्युदयचम्पू वा जीवन्धरचम्पू, एतत् सर्वं वस्तुतः रामायणचम्पू पूर्वतनकृतयः भवन्ति। तदनन्तरं पुनः भोजराजस्य रामायणचम्पू भवति। अयं महोदयः वस्तुतः भोजराजस्य रामायणचम्पू सुन्दरकाण्डपर्यन्तमेव अस्ति इति श्रूयते। तद्वयं न जानीमः, भोजराजेन तावत्पर्यन्तमेव कृतमिति। अनन्तरं युद्धकाण्डस्य लक्ष्मणसूरी इत्यनेन कृतमित्येव एवं वाक्प्रचारः अस्ति एव। कारणं तद् वस्तुतः अवगन्तुं शक्नुमः वयं। सुन्दरकाण्डपर्यन्तं या रचनाशैली अस्ति ईषदिव सरला, किञ्चित् अन्यप्रकारः भवति। युद्धकाण्डस्य सन्दर्भं प्रति वयं गच्छामः तर्हि तत्र वयं किञ्चित् पाण्डित्यप्राधान्यं वयं द्रष्टुं शक्नुमः। अनन्तरं प्रौढभाषापि तत्र भवति। सुन्दरकाण्डपर्यन्तं सरला भाषा भवति, तदनन्तरं किञ्चित् प्रौढभाषा इव दृश्यते। एवम् अन्यत् सर्वं
विषये आरम्भे भवतेन उक्तम् एनां पुराणनगरीं तद् बहु प्रसिद्धमस्ति एनां पुराणनगरीं नगरीं नगरी इति सालां सालाभिरामभुज निर्जित यक्षराज इति श्लोकः अत्यन्तप्रसिद्धः श्लोकः अस्ति तस्य किं वदामः हैंड फ्री इति यत् वयं वदामः खलु कृतहस्तता इति यद् भवति तद् वयं द्रष्टुं शक्नुमः यदा यदा तत्र सीता स्वयंवरस्य सन्दर्भः एते सर्वे तत्र दशरथ यदा एवं विश्वामित्रस्य प्रवेशसन्दर्भेऽपि वयम् एकं गद्यभागं वयं पश्यामः आकर्षकं दृश्यते तदनु जनकराजधानीं रामलक्ष्मण कौतुकाद अनवरत पतितेन विकल कुवलय निलयोपचीयमान मेचक मरीचि मलिम्लुचेन पौरनारी लोचन रोचिषा खचित नरपति पथां विश्वामित्रः प्रविश्य दशरथ तनयौ इदम् अभाषत प्रयोगस्य सौन्दर्यमस्ति वस्तुतः मलिम्लुचेन एवं विकल कुवलय उपचीयमान मेचक मरीचि मलिम्लुचेन इत्यादि प्रयोगस्य किञ्चित् सौन्दर्यं तत्र अस्ति किञ्चित् कादम्बरी शैडो इति छाया इव तत्र दृश्यते अनन्तरम् एवमेवं प्रयोगः तत्र दृश्यते अस्य सौन्दर्य आस्वादनाय एतस्य प्रयासः विद्वान् भोजराजः इत्यस्य प्रयासः अत्यन्तं सफलः जातः अयं बहु किं वदामः वयम् अभिनन्दनस्य अयं पात्रमस्ति अयं विषयः बहु दीर्घः विषयः वदामः चेत् बहु अधिकं वक्तव्यं भवति भवतां समयानुसारम् 8:00 इयं गोष्ठी भवति इति अस्ति इतोपि अहं 5 निमेषम् अधिकं स्वीकृतवान् तथापि मामत्र भवन्तः आहूतवन्तः एतत् श्रोतुं मम अवसरः कल्पितः इति अहं कृतार्थः अस्मि एकवारं सर्वेभ्यः शुभकामनाः विद्वान् भोजराजाय अभिनन्दनानि टीम 3 इति गणाय अपि मम पक्षतः अभिनन्दनानि संस्कृत साहित्य आस्वादनाय भवन्तः एतादृशकार्याणि कुर्वन्ति इति अत्यन्तं शुभोदर्काणि भवद्भ्यः सर्वेभ्यः पुनरेकवारम् अभिनन्दनं धन्यवादश्च जयतु संस्कृतं जयतु भारतम् आचार्येभ्यः धन्यवादाः यदा आचार्यणं भाषणं चलति स्म तदा अहं शृण्वन्नेव उपविष्टः यदा भाषणं समाप्तं ततः स्मृतं तत्र उक्ताः विषयाः मया लेखनीयाः आसन् इति अतः द्वितीयवारम् एतत् रेकार्ड् श्रुत्वा ते सर्वे विषयाः उल्लेखनीयाः तथा यथा भवद्भिः उक्तं चम्पूं शृण्वन्तः वयं तत्र अस्मानं विस्मृतवन्तः इति तथा आचार्यं वचनं शृण्वन्तः वयमपि स्वात्मानं विस्मृतवन्तः तथा भूत् अस्मिन् कार्यक्रमे समागत्य अध्यक्षम् ऊढ्वा अध्यक्षवचनानि उक्तवद्भ्यः आचार्येभ्यः विजयकुमार मेनन् वर्येभ्यः धन्यवादाः प्रायः निर्गताः केनचित् कारणेन इति भावयामि एवं कार्यव्यापृतिः अपि स्यात् तेषां तथैव अत्र समागताः आसन् अस्माकं वेदविज्ञानगुरुकुलस्य प्राचार्यः महाबलेश्वरभट्टः तेभ्यः अपि धन्यवादान् समर्पयामि तथैव अस्मान् प्रोत्साहयन्तः आगताः अस्माकं मित्राणि सहचराः संस्कृताभिमानिनः सर्वेभ्यः अपि धन्यवादं समर्पयन् मङ्गलम् आचरामि कार्यक्रमः अयम् अत्र परिसमाप्यते अग्रिमे मासे नूतनं विषयं स्वीकृत्य आगच्छामः तत्रापि भवन्तः सर्वे आगत्य संस्कृतस्य आस्वादनं कुर्वन्तु इति निवेदयन् मङ्गलं प्रति गच्छामि ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः